ହାଏ ଫ୍ରେଣ୍ଡସ୍, ଦେଖିପାରୁଥିବେ ଏଇଟା ଆମର ଖଇରପାଲି ନୂଆପଡ଼ାର ଗଣେଶ ପେଣ୍ଡାଲ। ଏଇ ବର୍ଷଟା ହେଉଛି। ଦେଖୁନ୍ କେନ୍ତା ହେଇଛି, ଭଲ ହେଇଛି କି ଖରାପ ହେଇଛି, ଟିକେ ଦେଖିବେ ଆଉ କମେଣ୍ଟ ଟିକେ କରିବେ। तस्य धारा हरिशूरवादिकष्टाभिन्दर्णविभिः भिन्ममानः सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुभगं चैव माङ्गल्यं सिन्दूरं प्रतिगृहता। ॐ गं गणपतये सिन्दूरं समर्पयामि। प्रतिगृह्यता। ओम नमो गणेश्वराज महाउलग्न निवारणार्थे नवीन वस्त्रं समर्पयामि। जीवासुवास परिणीतो गतौत्रेयं भवति जायमान तं धीरास कवय उन्नयन्ति स्वाधेय मनसा देवयन्ति। अंग नमो गणेश्वराय तव चरणारविन्द प्राप्तयमानस्य अभीष्टकामना सिद्धि प्राप्ति निमित्तार्थे मनोकल्पित मनोवाञ्छित फल प्राप्ति निमित्तार्थे नवीन वस्त्रं समर्पयामि। लक्ष्मीश्च वसति सौम्ये सोमनस्य सदास्तु मे। जाहारजमदग्ने श्रद्धाय मेधाय काम इन्द्रियाय ताहं प्रतिगृह्णामि। यशसा च बलेन च यद्यस सरसामन्त्रसकार विपुलं पृथो परिधानं सर्वाभरणभूषितं सितपद्मासन सन्तं सारुढसुरोत्तमं चतुःपत्रं विनाशं च सुरलोचन विराजितं सप्तहंसं चतुर्शृङ्गं सप्तजिह्वादिशिशकं प्रसन्नमनिशं ध्याय सर्वकामार्थसिद्धिदमं पुण्याहं पुण्याहं एवमस्तु विज्ञापयमुच्यताम्। गोब्राह्मणेभ्य शुभं भवतु राज्यप्रदानं सन्ते भवतु नागोत्रस्य लवगुप्ताय तद्भार्यायं धर्मपत्नी। स्यासुरस्तवलक्षणं वरुणमदारवीमरुणं धेनुमुद्रा महामुद्रारतिकशुद्धि प्रवर्तिताग्निज्योतिरभिज्योति चन्द्रज्योतिरदृश्यते सुदेवज्योतिरूपेण दीपयामि निरन्तरं कर्पूरवर्ति संयुक्तं वन्दिना योगितं मया पारत्रिकमिदं दिव्यं वहाभवतीश्वरो चन्द्रादित्यधरणे विद्युदग्रतमेव च तमेव सर्वज्योति सिंहारतिगमति गृह्यताम्। ॐ गं गणपतये आरतिकं समर्पयामि। ॐ वरुणागमारतिकं समर्पयामि। आदित्यादिनवग्रहारतिकं समर्पयामि। इष्टदेवताय कुलदेवताय आरतिकं समर्पयामि।